सर्वेभ्यो विद्वद्भ्यो नमो नमः। संस्कृत विश्व कुटुंबे डॉक्टर चंद्रकांत दत्त शुक्ल महोदय आज्ञप्तोस्मि आदिष्टोस्मि अनुरुद्धोस्मि यत्किंचित् अस्मिन् संस्कृत सप्ताह समारोहस्य समापनोत्सवे किंचित् निवेदयति। अद्य गणेश चतुर्थी वर्तते। सर्वप्रथमम् अहं स्वपौत्रं वरदं प्रार्थये यत् स श्लोकेन गणेशवन्दनं कुर्यात्। तदनु यदि अन्यानपि श्लोकान् श्रावयितुमिच्छति तर्हि स एवं कर्तुम् अनुमतोऽस्ति। वरद शुक्लः वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा पारन्ते परमदुषोदस्य दृशि ब्रह्मादीनामपि स्वयि गिरः अथा वाचः सर्वस्वमतिपरिणामावतीर्णन् ममाप्येषस्तोत्रे परनिरपवादः परिकरः। तर्हि अद्य मम अङ्कनियन्त्रमपि अस्वस्थमिव दृश्यते। यदि भवतां सकाशे मम विचारा आगच्छन्ति तर्हि सौभाग्यशाली अहमस्मि। यदि न आयन्ति तर्हि ईश्वरेच्छा बलवती। मया विश्वसंस्कृतकुटुम्बे प्रसारितानि सर्वाण्यपि अनुष्ठानानि प्रायः आद्यन्तं श्रुतानि। विद्वद्भिः आचार्य निरंजन मिश्र महाभागै, डॉक्टर जगन्नाथानंद झा महाभागै, अन्यैश्च विद्वद्भिः रसराज महोदयै, आचार्य धर्मदत्त चतुर्वेदीभिः, अन्यैश्च विद्वद्भिः युवभिर्वा प्रौढैर्वा ये विचारा प्रकटिता ते सर्वेपि अभिनन्दनीया सन्ति। संस्कृतस्य सप्ताहोत्सवे वयं सप्ताहपर्यन्तं किमपि प्रस्तोतुं सन्नद्धा भवामः। यद्यपि संस्कृत भाषिणां कृते, संस्कृतस्य छात्राणां कृते, संस्कृतस्य अध्यापकानां गुरूणां कृते नास्ति कापि विशिष्टा आवश्यकता संस्कृतस्य, तथापि ये संस्कृतं न जानन्ति, ये संस्कृतं विषयत्वेन न पठन्ति, संस्कृतस्य काचित् परम्परा नास्ति, ये च संस्कृते रुचिं निदधति तेषां कृते विशेषतः संस्कृतस्य सप्ताह आयोज्यते। बहुकालात् पूर्वं रक्षाबंधन पर्वणि, श्रावणी पर्वणि वेदरक्षार्थं श्रावणीया क्रियते। तस्मिन्नेव दिने अस्माभिः संस्कृतदिनम् अनुष्ठेयम् इति सर्वकारेण तदानीन्तनेन ज्ञापितमासीत्। संस्कृतस्य प्रचार प्रसारार्थं बहुभिः मनुजैः, ऋषिभिः, लेखकैः, कविभिः, संस्थाभिः, संस्थानैः, अन्याभिश्च सामाजिक संस्थाभिः बहु कृतं, बहु क्रियते च। संस्कृतं न कस्यापि क्षेत्रस्य भाषा, न कस्यापि देशस्य भाषा, न कस्यापि प्रान्तस्य भाषा, न कस्यापि विशिष्टस्य परिवारस्य भाषा, न कस्याचिद् विशिष्टाया जाते भाषा, न कस्यचिद् विशिष्टस्य वर्णस्य भाषा, न कस्यचित् विशेष जनसमूहस्य भाषा इति प्रत्यक्षं वयम् अवगच्छामः। किन्तु तथापि बहवो जना येषां दृष्टिः केवलं मतलाभाय एव केन्द्रिता भवति, ते कदाचित् वदन्ति यत् संस्कृतं कस्यचित् विशेष वर्गस्य भाषा, कस्यचित् विशेष वर्गस्य क्या स्पष्टं वदन्ति ब्राह्मणानां भाषा। तर्हि अस्माभिः न सा पठनीया। अद्यत्वे बहुषु संचार माध्यमेषु, सामाजिक संचार माध्यमेषु
प्रायः प्रचारः क्रियते यत् संस्कृतस्य अध्ययनम् अस्माभिः कथं करणीयं वयं न करिष्यामः इति। एवं कृते सति स्वपादयोः स्वात्मनैव कुठारपाठः करिष्यते। संस्कृतं हि नाम दैवी वाक् अन्वाख्याता महर्षिभिः। संस्कृतस्य द्विविधं रूपं मम पूर्वतनैः वक्तृभिः प्रतिपादितमेव। लौकिकं संस्कृतं वैदिकं संस्कृतं। वैदिकं संस्कृतं पूर्वतरं, लौकिकं तस्मात् अनन्तरं। वैदिक संस्कृते ज्ञानस्य महती परंपरा वेद माध्यमेन, संहिता माध्यमेन, ब्राह्मण माध्यमेन, आरण्यक माध्यमेन, उपनिषद माध्यमेन, वेदांग माध्यमेन च बहु प्रचारिता वर्तते, बहु सम्यक् व्याख्याता वर्तते। अहम वेदमेव यदि 15 मिनट पर्यन्तम् आश्रित्य वदामि तर्हि कालः सह विलुप्तः स्यात्। अहं वेदस्य माहात्म्यं भवद्भिः श्रुतम् एव। तस्य श्रुतिमात्रेण अमन्दम् आनन्दं वयं विन्दामः। अद्यत्वे सञ्चारमाध्यमेषु रुद्राष्टाध्याय्या पाठः, रुद्रमन्त्रः दीयन्ते। तान् भवन्तः दृष्ट्वा स्व आनन्दं वर्धयितुं क्षमा सन्ति। तर्हि अद्यत्वे प्रायः 10म्यां कक्षायां, 11 वा 12 वा प्रायः जनाः संस्कृतविषयं पाठ्यत्वेन न गृह्णन्ति। तत्र हेतुरस्ति यत् सा अर्थकरी नास्ति। केचित् जनाः प्रायः जुलै अगस्त मासयोः वृत्तपत्रेषु लेखान् प्रकाशयन्ति यत् संस्कृते वृत्तेर्व्यवसायस्य रोजगारस्य वा अनेकाः सम्भावनाः सन्ति। अनेकाः सम्भावनाः सन्ति। तत्र पूर्वं बहुकालात् पूर्वमेव विद्वद्भिः साधितमासीत्, भणितमासीत्। वयं संस्कृतं कथं पठामः? उत्तरं तैव ददति। ब्राह्मणेन निष्कारणं षडंगो वेदो ध्येयो गेयश्च। ब्राह्मणेन कः नाम ब्राह्मण? केवल तिवारी शुक्ला मिश्रा अयमेव ब्राह्मण? उताहो ब्राह्मीयं क्रियते तनु तपसा। ब्राह्मण ये वदन्ति यत् क्षुद्रस्य अर्थस्य कृते ब्राह्मणस्य देहोऽयं नास्ति। ब्राह्मणस्य देहोऽयं क्षुद्रकामाय नेष्यते, कृच्छ्राय तपसे चैव प्रेत्यानन्त सुखाय च। तर्हि रोजगाराय, वृत्त्यै, व्यवसायाय वा संस्कृतम् अध्येतव्यम् इति न मे रोचते। संस्कृताध्ययनं, संस्कृतेन परिचयः तु सर्वैरेव विधेयः। संस्कृतेन परिचयः अस्माकं राष्ट्रीयताया, अस्माकं भारतीयताया प्रत्यभिज्ञानं वर्तते। कोऽपि स्यात्, कापि स्यात्, कस्यापि जनकस्य पुत्रो स्यात्, पुत्री स्यात्, कस्यापि ग्रामस्य निवासी स्यात्, नगरस्य निवासी स्यात्, कस्यापि राज्यस्य निवासी स्यात्, तेन अवश्यं संस्कृतम् अवगन्तव्यम्। संस्कृत अवगमनेन तस्य दृष्टिर्विशाला जायते। स योग्यताम् अर्जयति येन यया स स्वसंस्कृत्या द्वारं प्रवेष्टुं समर्थो भवति। संस्कृते सूक्तयः सन्ति, संस्कृते काव्यानि सन्ति, महाकाव्यानि सन्ति, मुक्तकानि सन्ति, नीतिकाव्यानि सन्ति, पुनश्च कथा सन्ति, उपन्यासाः सन्ति, कादम्बरी इति अपरपर्याय उपन्यासाः सन्ति। तत्र किं भवति? ते चारित्र निर्माणार्थम्, आत्मबलप्रदानार्थम् एव ते बलं प्रददति। अस्माभिः काव्यं क्रियते, अस्माभिः शास्त्रं पठ्यते। किमर्थम्? अनेन रोजगारं लब्धुं नैव। रोजगारं तु लभन्ते एव। केचित् ये अत्युत्साहिनो जना वर्तन्ते संस्कृते, रोजगार अवसरान् वयं दातुं शक्नुमः। अरे भवन्तः किं दास्यन्ति? यः ज्योतिषी वर्तते, यः कर्मकाण्डी वर्तते, यः आयुर्वेद शास्त्री वर्तते, यः वास्तुशास्त्रविद वर्तते,
तस्य कृते तु स्वयमेव तत्र व्यवसायः कश्चित् विद्यते। यदि कश्चित् वदति, यदि कश्चित् शास्त्रीय संगीतं जानाति, यदि कश्चित् कथावाचनं जानाति, तेनापि तस्य योगक्षेमं भवत्येव। अतः मान्यः, मम इयं विचारणा वर्तते, अभ्यर्थना वर्तते, प्रार्थना वर्तते, प्रणयो वर्तते यत् संस्कृतं स्वान्तः सुखाय अवश्यं पठन्तु। संस्कृतः सेव्यतां कथं? स्वान्तः सुखाय। इयम् अत्यन्तं विशिष्टा वाणी। सुरभारती कथ्यते, देववाणी कथ्यते। यः कोऽपि एनां पठति स देवो भवति, देवोपमगुणैः संयुक्तो भवति। ये गुणा दैवी सम्पत्त्या कथिता ते सर्वे कारयन्ति, चिन्तां विनाशयन्ति, सुरभारती विजयते। मया अनेका रचना अपि लिखिता, ता अपि यत्र प्रस्तोतुम् अहम् अवसरं न लभे, यतोहि कालस्तादृशो तादृश उदारो नास्ति। स्वातंत्र पूर्वम् अस्माकं बहुभिः कविभिः पुरातनैः रचना प्रणीता, समृद्धीकृता संस्कृत साहित्यस्य वास्यु। व्यक्तयः वास्यु, संस्था वास्यु, संगठनानि वास्यु। संस्कृतस्य संभाषणार्थं ये प्रयत्नान् समाचरन्ति तेभ्यो नमः। ये अवगमनार्थं प्रश्नमञ्चं चालयन्ति तेभ्यो नमः। ये संस्कृतस्य गौरवरक्षणार्थं श्लोकपाठमेव कुर्वन्ति तेभ्यो नमः। केवलं प्रवेशमात्रेण अग्रे चलितुं ते शक्तिं लप्स्यन्ते इति मे अभिप्रायः। भवद्भिः यदिदम् अनुष्ठानं सप्ताहव्यापी विरचितं, तत्कृते चंद्रकांत शुक्ल महोदयः तेषां मित्राणि च धन्यवादार्हा। यै स्वप्रयत्नैः स्वान्तः सुखार्थमेव इदं प्रसारणं क्रियते, यत्र आगत्य मादृशा अनेके जनैः समं परिचयं कुर्वन्ति, संलग्ना भवन्ति, तेषां पुरः स्वविचारान् प्रकटीकर्तुम् इच्छन्ति, प्रभवन्ति च। मान्याः सर्वेपि श्रोतारः, भवन्तः केवलम् इदमेव जानन्तु यत् संस्कृतं सर्वेषां भवतां भाषा वर्तते। संस्कृतेन परिचयः भवतां कर्तव्यमस्ति। संस्कृतेन परिचयः भवतां प्रत्यभिज्ञानमस्ति। यदि भवन्तः वदन्ति अहं भारतीय, तर्हि भारतीयता लक्षणं किं? वद, अहं संस्कृतं जानाति। श्लोकं वद, अहं वदामि। काव्यं पठ, अहं पठामि। लिख किमपि संस्कृते, लिखामि। इत्येतत् सर्वमपि भारतीयताया अप्रतिमः अनितरसाधारणं लक्षणं वर्तते। यदि भारतीयः सन् विदेशेषु गच्छति, तत्र जना पृच्छन्ति भवद्भिः संस्कृतम् अधीतं वा? यदि तस्योत्तरं भवति नकारात्मकं, तर्हि स पंके गौरी उसीदति। तर्हि अहम् अधिकम् अनुक्त्वा केवलम् इदमेव वदामि यत् यथा विद्वद्भिः संस्कृतस्य सेवा क्रियते, तथैव पत्रपत्रिकाभिः, सावधिक पत्रिकाभिरपि संस्कृतस्य सेवा क्रियते। कतिपयदिनपूर्वं मया संस्कृत निनादस्य तत्र पुस्तकपटले फेसबुके विज्ञापनं दृष्टं। बहुकालात् अपूर्वमेव अमृत धारावर्षिण्या काव्यामृत धाराया चर्चा कृता। तो ये अरविंद तिवारी महोदया, जगदानंद झा महोदया, अन्ये च विद्वांसः पत्रिकाः चालयन्ति, तेपि संस्कृतस्य प्रचारं कुर्वन्ति। यं विषयं विश्वविद्यालयाः पाठयितुं न अवसरं लभन्ते, यान् विषयान् अधिकृत्य रचिता रचना पाठ्यक्रमेषु न दृश्यन्ते,
तादृशानां रचनानां समयतः प्रकाशनं पत्रिकाभिः क्रियते। एवमेव सम्भाषणस्य चर्चा अपि भवति। सम्भाषणसन्देशनामकं पत्रं सेवां विदधाति। अर्वाचीन संस्कृतं संस्कृतप्रतिभा इत्येतादृशा पत्रिका संस्कृतस्य नवनवं रचनात्मकं पीयूषं पाठकेभ्यः प्रददति। अस्माकं समकालीना ये कवयः सन्ति, विद्वांसः सन्ति, अभिराज राजेंद्र मिश्र महाभागा वा स्युः, रसराज त्रिपाठी वा भवतु, आचार्य रेवा प्रसाद द्विवेदिनो वा स्युः, अन्ये च ये सन्ति कवयः रचनाकारा ते स्युः, तैः संस्कृते किमपि नवमेव तत्त्वं तत्र संस्थाप्यते। एतेन संस्कृतस्य यथा प्राचीनकाले प्रासंगिकता आसीत् तथैव वर्तमाने नेहसि अपि तस्य संस्कृतस्य प्रासंगिकता वर्तते। अहम् अधिकमनुक्त्वा केवलम् इदमेव निवेदयामि यद् भवद्भिः मम बालचापलं यथा सोढं तत्कृते भवन्तः धन्यवादार्हाः सन्ति। संस्कृतस्य प्रचारः प्रसारः स्यात्, स्वान्तः सुखाय स्यात्। ये पाठ्यविषयत्वेन ग्रहीतुं शक्नुवन्ति ते अवश्यमेव कुर्वन्तु। सर्वकारेणापि पाठ्यनिर्धारणसमित्या अपि पुनश्च तत्तत्शिक्षामण्डलस्य नियमैरपि तादृशैरेव भाव्यं। यथा नवम्यां कक्षायां दशम्यां कक्षायां अतिरिक्तविषयत्वेन संस्कृतस्य ग्रहणं स्यात्, अग्रेपि एकादश्यां वा द्वादश्यां कक्षायां केवलं यदि अतिरिक्तविषयत्वेन गृहीतुं छात्रा अनुमता भवन्ति तदापि संस्कृतस्य कल्याणं भविष्यति, संस्कृत पाठिनां कल्याणं भविष्यति, संस्कृतस्य अध्यापकानां, श्रोतॄणां, द्रष्टॄणां सर्वेषामपि कल्याणं भविष्यति। अहम् अद्य यहि सामाजिक संचार माध्यमेषु कार्यक्रमाः प्रचाल्यन्ते, आचार्य मदन मोहन झा वा स्यात्, चंद्रकांत दत्त शुक्ल वा स्यात्, अरविंद तिवारी वा स्यात्, अन्ये च डाभी महोदया वा स्युः, सर्वेपि ये प्रयत्नान् आचरन्ति तेभ्यः प्रयत्नेभ्यो नमः। अधिकं किं वच्मि, केवलं ये मया उच्यते यत् अस्मद्देशे सर्वे अपि सुखिनः सन्तु। इदञ्च पद्यम् अहं सस्वरं पठामि। शोषितो नात्र कश्चित् भवेत् केनचित्, व्याधिना पीडितो नो भवेत् कश्चन। शोषितो नात्र कश्चित् भवेत् केनचित्, व्याधिना पीडितो नो भवेत् कश्चन। नात्र कोऽपि व्रजेत् दीनतां हीनतां, मोदतां मे सदा पावनं भारतं भाति मे भारतं भाति मे भारतं भूतले भाति मे नारतं भारतं भूतले भाति मे नारतं भारतं भूतले भाति मे नारतं भारतम्।